ॐ ऐं ह्रीं श्रीं आं ह्रीं क्रों यं रं लं वं शं शं सं हं ॐ हंसः सोऽहं सोऽहं हंसः शिवः श्रीचक्रस्य श्रीललितायाः मम प्राणः इह प्राणः मम जीव इह स्थिताः मम सर्वेन्द्रियाणि वान् मनः चक्षुः श्रोत्र जिह्वाग्राण वाक्पाणि पादपायु उपस्थलिङ्गानि इहैवागत्य अस्मिन् देहे सुखं चिरं तिष्ठातु स्वाहा। ॐ आसुनीते पुनरस्मासु चक्षुः पुनः प्राणम् इहानो देहि भोगम् जोक् पश्येम सूर्यम् उच्चरन्तम् अनुमते मृडयाः स्वस्ति। अमृतं वै प्राणाः अमृतम् आपः प्राणान् एव यथास्थानम् उपह्वयते प्राणप्रतिष्ठापनमुहूर्तः सुमुहूर्तो अस्तु। अस्मिन् सुमुहूर्ते आदित्यादि नवानां ग्रहाणाम् अत्यन्त अनुकूल्यता सहित शुभदृष्टिरस्तु। लोकाः समस्तात् सुखिनो भवन्तु।